भवत्याह नाम किम मम नाम सुहासिनी अस्ति भवती कस्याम कक्षायाम पठति अहम अष्टम कक्षायाम पठामि भवत्याह मातुः पितुः च नाम किम मम मातुः नाम पुष्पा पितुः च नाम प्रकाशः अस्ति भवती कुत्र निवसति अहम रांची नगरे निवसामि भवतः विद्यालयस्य नाम मम विद्यालयस्य नाम राजकीयबालविद्यालयः अस्ति भवतः कक्षाध्यापकः कं विषयं पाठयति मम कक्षाध्यापकः संस्कृतभाषां पाठयति भवतः अधिका रुचिः कस्मिन् विषये वर्तते मह्यं भाषाध्ययनम् अधिकं रोचते भवते किमर्थं भाषाध्ययनम् अधिकं रोचते अत्र कविताः सन्ति

उभावपि भोजनं पचतः भवतीं विद्यालयं कः प्रापयति मां कदाचित् माता कदाचित् च पिता विद्यालयं प्रापयति शिक्षकाभिभावकमेलनार्थं कः आगच्छति शिक्षकाभिभावकमेलनार्थं कदाचित् माता कदाचित् च पिता आगच्छति भवते भोजनार्थं किं रोचते मह्यं भोजनार्थं यवागू रोचते भवतः क्षेत्रे कस्य फलस्य उपलब्धिः अधिका भवति अस्माकं क्षेत्रे दृढबीजं पपीतकं च आधिक्येन प्राप्येते किन्तु मह्यं कदलीफलं रोचते भवती प्रातः कदा उत्तिष्ठति अहं प्रातः षड्वादने उत्तिष्ठामि अपि भवती व्यायामं करोति आम् अहम् योगा भ्यासम किं मी किम् विद्यालये कस्येत तो योग शिक्षा कहाः अस्ति आम अस्माकम् विद्यालये एका योग शिक्षिका अस्ति सा अस्मान् योगम अन्यान् च शिक्षायति किम् भवते एक्रीडनम् रोचते महियम कंदुका क्रीडा रोचते महियम अभ्यन्तरीय क्रीडा रोचते भवते मामपि अहम टेबल इति क्रीडामि अभी भवान वीडियो गेम क्रीडति वीडियो गेम मह्यम न रोचते मह्यम क्रीडांगणे क्रीडन रोचते यथा कबड्डी। यबड्डी क्षेत्रे का नदी प्रवहती मम बहुनी उद्यानानि सन्ति बहूनी तत्र. भ्रमणार्थम् गच्छामहः। भवान कुत्र भ्रमणार्थम् गच्छति? वयं उद्याने भ्रमणार्थम् गच्छामहः। अस्माकम् नगराद् बहि हि पर्वतः अस्ति। तद् भ्रमणार्थम् बहु उत्तमम् स्थानम् वर्तते। किम् भवत्याहाग्रामे कृषिक्षेत्रम् वर्तते? आम् अस्माकम् ग्रामे बहु कृषिक्षेत्रम् वर्तते। तत्र अरण्यमपि वर्तते तस्मिन् अरण्ये एकः निर्झरः अस्ति किं भवता निर्झरः दृष्टः किन्तु द्रष्टुम् इच्छामि मम ग्रामम् आगच्छतु अहं भवन्तं निर्झरं दर्शयिष्यामि ओहो अद्य अत्यन्तं उष्णता वर्तते सम्प्रति वृष्टिः भवेत् भवतः क्षेत्रे वातावरणं कीदृशं वर्तते

तत्र शीतकाले बहु हिमम् पतति भवत्याः रुचिकरं पर्व किम् अस्ति मम रुचिकरं पर्व दीपावली वर्तते दीपावली मह्यमपि रोचते किन्तु रङ्गोत्सवे मम अधिका प्रीतिः होल्याम् वयम् बहुरङ्गं क्रीडामः उत्सवेषु वयम् बहुमिष्टान्नानि खादामः आम् यथा सेवय्या इति ईदपर्वणः विशिष्टः पाकः वर्तते पर्वसमये मेलके भ्रमणम् अपि बहु रोचते आम् मह्यमपि भ्रमणं रोचते भवतः विद्यालये स्वतन्त्रतादिवसः कथम् आयोज्यते वयं राष्ट्रध्वजम् उत्तोलयामः राष्ट्रगानं गायामः मोदकमपि खादामः एवमेव गणतन्त्रदिवसं अप आयोजयामः अक्टोबर मासस्य दिनांक वयम स्वच्छता दिवस रूपेण परी पालयाम विद्यालयसु मातृभाषा दिवस अपोज्य यो हि फेब्रुवारी मास्य एकाशती दिनांकेवती भवत बव गृहे मम गृहे मातापितरौ पितृभ्यः पितृभ्यः जायचे तथा च अस्माकम् एका भगिनी वर्तते किं भवान् कदाचित् स्वस्य मातुलगृहं गच्छति आम् अहम् अवकाशदिनेषु मातुलगृहं गच्छामि तद् बहु आनन्ददायकं भवति तत्र मम मातामह मातामही मातुलः मातुली मातृस्वसादयश्च सन्ति मम मह बहु कथा श्रावती किंतुगृहम ग्छसी आहम तो मतुस्तियों पितृभगि च उभ गृह गच्छा मम पितृभि गेहे एक शुनक च चलेते मम गेहे तो गाव वत्साः च वर्तन्ते मम ग्रामे महिष्यः अजाः चापि सन्ति मम गेहे एकः शुकः आसीत् एकस्मिन् दिवसे सः पिञ्जाद्बहिः उड्डितः अहम् अधिकम् आनन्दम् अनुभूतवान् भवत्यै विद्यालयावकाशे कुत्र भ्रमणं रोचते मह्यम्

आम राजनीतो गन तो काम हाँ असम ममस्वप्नम् एवरेस्ट पर्वतारोहनम् वर्तते अहम् तो सैनिका ह भवितम्